अयदन्त देवास्तानि तानि देवा अयदन्त देवास्तानि देवास्तानि तानि देवा देवास्तानि धर्माणि धर्माणि तानि देवा देवास्तानि धर्माणि तानि धर्माणि धर्माणि तानि धर्माणि प्रथमानि प्रथमानि धर्माणि तानि धर्माणि प्रथमानि धर्माणि प्रथमानि प्रथमानि धर्माणि धर्माणि प्रथमान्यासन् आसन् प्रथमानि धर्माणि प्रथमान्यासन् प्रथमान्यासन् आसन् प्रथमानि प्रथमान्यासन् आसन् नित्यासन् देहा हते देहनागं काकं हते देहनागं नागं नागं हा नागं महिमानः महिमानः नागं हा नागं महिमानः नागं महिमानः महिमानः नागं नागं महिमानः सचन्त सचन्त महिमानः नागं नागं महिमानः सचन्त महिमानः सचन्त सचन्त महिमानः महिमानः सचन्त यत्र यत्र सचन्त महिमानः सचन्त यत्र यत्र सचन्त सचन्त यत्र पूर्वे पूर्वे यत्र सचन्त यत्र पूर्वे पूर्वे यत्र पूर्वे पूर्वे यत्र साध्याः साध्या पूर्वे यत्र पूर्वे साध्याः पूर्वे साध्या पूर्वे पूर्वे साध्या सन्ति सन्ति साध्या पूर्वे साध्या सन्ति साध्या सन्ति साध्या सन्ति देवाः देवा सन्ति साध्या सन्ति देवाः सन्ति देवा सन्ति देवाः देवा इति देवाः।